श्रीमन्नारायणीयं दशकं 87 कुचेलनामा भवतः सतीर्थ्यतां गदः ससान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादिनिस्पृहो दिनानि निन्ये प्रशमी गृहाश्रमी समानशीलापि तदीयवल्लभा तथैव नोचित्तजयं समेयुषी कदाचिदूचे पदवृत्तिलब्धये रमापतिः खिन्न सखा निषेव्यते इति ऋतोऽयं प्रियया शुद्धार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदा लोकनकौतुकाद्ययौ वहन् पटान्ते पृदुकानुपायनम् गतोऽयमाश्चर्यमयीं भवत्पुरीं गृहेषु शैभ्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवाप निर्वृतिं तवाति सम्भावनया तु किं पुनः प्रपूजितं तं प्रियया च विजितं करे गृहीत्वा कथयः पुरा कृतं यदिन्तनार्थं गुरुधार चोदितैरपर्तु वर्षं तदमर्षिकानने त्रपाजुषोऽस्मात् पृथुकं बलात् प्रगृह्य मुष्टौ सकृदाशि ते त्वया कृतं नन्वियतेति सम्भ्रमाद् रमा किलोपेत्य करं रुरोधते भक्तेषु भक्तेन समानितस्त्वया पुरीं वसन्नेक निशां महासुखं बता परेद्युर्द्रविणं विनाययौ विचित्ररूपस्तव कल्पनुग्रहः यदि ह्यया शिष्यमदास्य दस्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीला स्मितमग्नतिः पुनः क्रमादपश्यन् मणिदीप्रमालयम् किं मार्गविभ्रं च इति भ्रमन्क्षणं गृहं प्रविष्टः स ददर्श वल्लभां सखीपरीतां मणिहेमभूषितां बुबोध च त्वत्करुणां महाद्भुताम् सरत्नशालासु वहन्नपि स्वयं समुन्नमद्भक्तिभरो मृतं ययौ त्वमेव मा पूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गतान् श्रीहरये नमः श्री పొన్ను గురువాయూరప్పనే శరణం శ్రీ చోటానికరే భగవతి అమ్మయే శరణం ఆనంద చిన్మయనే శరణం నారాయణ అఖిల గురు భగవన్ నమస్తే सर्वत्र गोविंद नाम संकीर्तनम गोविंदा गोविंदा।